गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा य सुशुङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरनावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमो मोदा मोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलम् हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा सुसंग ग्रो क्षिप मृतघटाय च सुरबृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्नमस्तकाय चरणावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदा सिद्धिविज्ञानरूपिणे प्रकृष्ट पापनाशाय फलदायास्तु मङ्गलम् मङ्गलम् घननादाय मङ्गलम् हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु विज्ञा मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदास्तु मङ्गलम् य सुशङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मंगलं, घननादाय मङ्गलम् हरनुनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा य सुशङ्घाग्रो क्षिप्ता मृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गांगेय सहजाय सदात्मने गौरी प्रिय तनुजाय गणेशाय अस्तु मंगलम नाग यज्ञोपवीताय नत विघ्न विनाशिने नंद्यादि गणनादाय नायकाय अस्तु मंगलम चंद्रादि वंदिताय चिदात्मने ईशान प्रेम पात्राय चेष्टदाय अस्तु मंगलम सुमुखा य सुशङ्घाग्रौ क्षिप्तामृतघटाय च सुरबृन्द सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्नमस्तकाय चरनावनतानन्त तरणायस्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलम् हरनुनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इबवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा य सुशङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विरसन्मस्तकाय चरणावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलं प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलं मङ्गलं घननादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् य सुशङ्घाग्रौ क्षिप्तामृतघटाय च सुरबृन्द सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरनावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदास्तु मङ्गलम् य सुशङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरनावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलम् घननादाय मङ्गलम् हरनुनवे मंगलं, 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 मंगलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा य सुशुङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरणावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमो मोदा मोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्ण पापनाशाय फलदायास्तु मङ्गलम् मङ्गलम् घननादाय मङ्गलम् हरनूनवे मङ्गलं विघ्नराजाय विघ्नहत्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गांगेय सहजाय सदात्मने गौरी प्रिय तनुजाय गणेशाय अस्तु मंगलम नाग यज्ञोपवीताय नत विघ्न विनाशिने नंद्यादि गणनादाय नायकाय अस्तु मंगलम इव वक्त्राय चंद्रादि वंदिताय चिदात्मने ईशान प्रेम पात्राय चेष्टदाय अस्तु मंगलम सुमुखा सुसंगढग्रो क्षिप मृतघटाय च सुरबृन्द सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्नमस्तकाय चरणावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदा सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलम् हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा य सुशङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरनावनतानन्त मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय य सुशङ्घाग्रौ क्षिप्ता मृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्नमस्तकाय चरनावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदास्तु मङ्गलम् य सुशङ्घाग्रो क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलम् घननादाय मङ्गलम् हरनुनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुसङ्घाग्रौ क्षिप्त मृतघटाय च सुरबृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरणावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदा सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलम् हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गांगेय सहजाय सदात्मने गौरी प्रिय तनुजाय गणेशाय अस्तु मंगलम नाग यज्ञोपवीताय नत विघ्न विनाशिने नंद्यादि गणनादाय नायकाय अस्तु मंगलम इव वक्त्राय चंद्रादि वंदिताय चिदात्मने ईशान प्रेम पात्राय चेष्टदाय अस्तु मंगलम सुमुखा य सुशङ्घाग्रौ क्षिप्तामृतघटाय च सुरबृन्द सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्नमस्तकाय चरनावनतानन्त तरणायस्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलम् हरनुनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय य सुशङ्घाग्रौ क्षिप्तामृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्मस्तकाय चरनावनतानन्त तरणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मंगलं। गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदम् पुण्यम् मङ्गलप्रधयार्धरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये गजाननाय गाङ्गे सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नत विघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखा य सुशङ्घाग्रौ क्षिप्ता मृतघटाय च सुरबृन्द निषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राद्ध विरसन्नमस्तकाय चरनावनतानन्त तरणायस्तु मङ्गलम् वक्रतुण्डाय वटवे वन्दाय वरधाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रधयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये